गणानां गणपतिं हवामहे कविं कवीनामुपमश्रावस्तमं ज्येष्ठराजं ब्रह्माणां ब्रह्मणस्पदान् शृण्वन्नोतिभिस्सीदसादानं उद्यं जातवेदसं देवं वाहन्ति केतवाः विषे विश्वाय सूर्यम् अपद्येतायवो यथा नक्षत्रायं जक्षुषीः सूराय विश्वचक्षसे अदृश्रमस्य केतवो विरश्मयोजनाम् अनु राजन्तो अग्नयो यथा धरणिर्विश्वदर्शतो ज्योतिष्कृतासि सूर्या विश्वमाभासिरोचनम् प्रत्यं देवानां प्रत्यङ्गुदेशिमानुषान् प्रत्यं विश्वं स्पर्दृशे येनापापकदक्षासाभरण्यं तञ्जनाम् अनु त्वम्बारुणपश्यासि विद्यामे शिरजस्मृत्वः मिमानो अब्रुवीः पश्यन्जन्मानि सूर्या सप्तत्वा हरितोरथेवहं दिदेव सूर्या शोचिष्केशं विचक्षण अयुक्तसप्तशुद्युतसूरोरथस्य नद्याः ताभिर्याति स्वयुक्तिभिः उद्भयन्तमासस्मरिज्योतिष्पश्यं तौत्तारं देवन्ते भद्रा सूर्यमगन् मञ्ज्योतिमुत्तमम् उद्यन्नद्यमित्रमः आरोहन्नुत्तारान्तिवम् हृद्रोगं मम सूर्यहरिमान् नीचनाशक सुगेषु मे हरिमान् प्रोपणाकाः सुतन्मसि अतो हारिद्रवेषु मे हरिमानन्नितत्मसि उदागातयमादित्यो विश्वे न सहसा सह शब्दं मह्यं रन्धगन्वो अहं वीशते राजं चित्रं देवानामुदादादनीतञ्चक्षर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षं सूर्या आत्मा जगातस्तस्तिशश्च सूर्यो देवीक्षसम्प्रोचामानां पर्यो न जोषाः मध्ये एति पश्चात् यत्र नरो देवयन्तो युगानि वितन्मते प्रति भद्राया भद्रं भद्राश्वाः हरितः सूर्यस्य चित्रा एतक्वा अनुमाद्या सह नमस्यन्तो दिवः पृष्ठमस्तु स्मरिद्या वा पृथिवीयस्ति सद्यः तत्सूर्यस्य देवत्वं तन्मायित्वं मध्यागर्तोर्पिता तं सञ्जाभार यदेदयुक्तहरितस्सधस्थादाद्रात्रीवासस्तनुते शिवस्मै तन्मित्रस्य वरुणस्याभिदक्षे सूर्यो रूपं कृणुतेद्योरुपस्थे अनन्तमन्यद्विषादस्य वाजः कृष्णमन्यद्धरितः सम्भारन्ति अद्यादे पापीता सूर्यस्य निरम्भासः विवृता निरापद्यात् तन्नो मित्रो वरुणो मामहं तावतीः सिन्धुः पृथिवी उदद्यौः इन्द्रं मित्रं वरुणमट्टिमाः पुरथो दिव्यः सुवर्णो गरुत्मान् एकं सद्विप्राः बहुधा वादं चिह्नीयमं मा तरिष्वा नमाहुः कृष्णं निगानं हराय सुवर्णा अपोमसा नादिपमुत्पादन्ति ता वा वृत्रन् सदा नादृतस्यादिधृतेना पृथिवीद्युज्यते हंसशोचिषत्वसूरन्तरिक्षसद्धोता आवेदिशतती धृतरो न सद् ऋषद्वारसदृतसद्यो मसदर्जा गोजार प्रजा अद्रिजारितं यत्वा सूर्यस्पर्धानुस्तमसा विद्यतासुरः अक्षेत्र विद्यताः तो भुवानान्यदीतयुः यतद्यसूर्यप्रभो नागा उद्यं मित्राय वरुणाय सत्यं भयन्ते भद्रादीते स्यामतमप्रियासो अर्यमन् गृणन्ताः उत्सौर्यो बृहदर्चीमिष्यश्रेत् कुरु विश्वाजनी ममानुषाणां समोदिवादादृशे रोचामानः कृत्वा कृतस्य ग्रोतः कर्तृभिर्भूत् ससौर्यप्रति पुरो न उद्गा एभिस्तोमेभिरेतशेभिरेवैः प्रणो मित्राय वरुणाय वोचो नाकसो अर्यम्ने अग्नये च विनः सहस्रं विशुरुधो रतन्त्रता वा नो वरुणो मित्रो अग्निः यच्छन्तु चन्द्रा उपमन्नो अर्कमानः कामं पूपुरन्तु स्तवानाः उद्वे एति सुभगो विश्वचक्षाः साधारणः सूर्यो मानुषाणां चक्षुः मित्रस्य वरुणस्य देवश्चर्मे एवयः समभिव्यक्तवांसि उद्वेगेति प्रसवीता जनानां महान् केतुरन्नवः सूर्यस्य समानं चक्रं पर्यापि वृत्सङ्गते दशो भाति धूषु युक्तः विभ्राजामानुषसामुपस्थाद्रेभैर्देत्यनुमध्यमानः ईशमे देवः सा विदाचच्छन्दगः सा मानुन्नप्राविनातिधामः दिवो रुक्मं गुरुचक्षाब्देति दूरे अर्थस्तरनिर्भ्राजामानः नूनञ्जनाः सूर्येण प्रसूतायन्नर्थानि कृणवन्नपांसि यत्र चक्रुरमृताः गातमस्मै श्येनो नदीयं नन्देति वाताः उदुत्यन्तरशतं वकृतिवगेति प्रतिपरे यदि माशिर्महाति देव एताशो विश्वस्मै दक्षासे अरम् शीर्ष्णशीर्ष्णो जगातस्तस्तुषस्पतिं समगा विश्वमारजाः सप्तस्वसारस्विदाय सूर्यं वहन्ति हरितो रथे
तञ्चक्षुर्देवहीतं शुक्रमुच्चरात् पश्येम शरदः शतं जीवेम शरदः शतं मण्महाम् आसि सूर्यबलादित्यमहाम् आसि भास्ते सतोमा हिमापानस्य तेऽर्धादे एव महाम् आसि मत्सोर्यश्रवासा महाम् आसि सत्रादे एव महाम् आसि मह्ना देवानाम् सूर्यः पुरोहितो विभुज्योतिरदाभ्यम् नमो निद्रस्य वरुणस्य चक्षासे महोदेवागतधृतं सा परिगता दूरे दृशे देवजाताय केतवे दिवस्पुत्राय सूर्यायुषं सदा सा मा सत्योऽग्निः परिपातु विश्वतोऽद्यावा जगत्रा तदवर्णः आनिशा विश्वामन्यन्निवीशिते यतेजाति विश्वाः वो विश्वाहोदे सूर्याः मते हते एव प्रतिभो निवासते यते दृशे विश्वतरैराधर्यसि प्राचीनामन्यदनो वर्तते रदौदन्येन ज्योतिषायासि सूर्या तेना सूर्यज्योतिषा बाधा सेतमो जगच्च विश्वामुदीर्षिभान्ना तेनास्मद्विश्वामनी रामना आहुतिमपामी वामपादुष्पम्यं सुवा विश्वस्य हि प्रेषितो रक्षासि प्रथमेणगन्निच्चरासि स्वधा अनु यदद्यद्वा सूर्यो बभ्रवा महैतन्नो देवा अनुमंसीरतक्रतुम् तन्नो द्यावा पृथिवी तन्न आप इन्द्र शृण्वन्तु वरदोहपं वचाः माशूने भूमसूर्यस्य सन्दृशी भद्रं जीवन्तो जरणामाशीमहि विश्वाः आत्मा सुमनासस्तु चक्षासः प्रजावन्तो अनमीवा अनागसः उद्यन्तन्त्वामित्रमहो दिवे दिवे ज्योज्जीवाः प्रतिपश्येम सूर्या महिज्योतिर्बिभ्रातन्त्वा विचक्षणभास्वन्तञ्चक्षुषे चक्षुषे मयाः आरोहन्तं बृहतः पाजासस्तरीमयं जीवाः प्रतिपश्येम सूर्या यस्याते विश्वा भुवानानि केतुना प्रचेरा ते निचाविशन्ते अक्तुभिः अनागास्तेना हरिकेश सूर्याह्नाह्नानो वस्यासावस्य सोदीः शन्नो भवचक्षासा शन्नो अह्नाशं भानुनाशं हिमाशं कृणेन यथा शमद्धं क्षमसन्दरो नेतत्सूर्यद्रवीणं धेहि चित्रम् अस्माकं देवा भगाः यजन्माने शर्मा यच्छतद्विपदे चतुष्पदे अतद्विपादूर्जगामानमाशीतं तदस्मै संयोरारभोदादातना यद्वो देवाश्च गिर्मजिह्वगाः गुरुमनासो बाप्रयुति देवहेळानम् परा वायो न अभिदिक्षुनागते तस्मिन् तदेनो वसवो निधेतना सूर्यो नो दिवस्वात् वातो अन्तरिक्षात् अग्निर्नः पार्थिवेभ्यः जोषाः सवितरिकस्याते हरश्शतं सवाङ्गरहाति पाहिनो विद्युतः पतन्त्याः चक्षुर्नो देवः साविता चक्षुर्न उतपर्पातः चक्षुर्धाता धातुनः चक्षुर्नो देहि चक्षुषे चक्षुर्विद्यैतनोभ्याः सञ्चेतं विचापश्येमाम् सन्दृशन् वामयं प्रतिपश्येम सूर्या विपश्येम चक्षासः बिभ्राट्रहत्पीबतु सौम्यं मध्वायुर्दधत्यज्ञपातामधिकृतं वाताजूतो यो आधिरक्षातित्मना प्रजाः कोकोशपुरुताभिराजति बिभ्राट्रहत् सुभृतं वाचसातामद्धर्मन् दिवो धरुणे सत्यमर्पीतम् अविग्रहाविग्रह तस्य हन्तामज्योतिर्यज्ञे असुरः सामन्नः इदं श्रेष्ठं ज्योतिषां ज्योतिरुत्तमं विश्वजिद्धानजुतिष्यते बृहत् विश्वभ्राट्भ्राजो महि सूर्यो दृशौरुपप्रथे सह ओजोच्यूतं विभ्राजं ज्योतिषास्मा अरगच्छोरोचनं दिवः हे देवा विश्वा भुवानान्याभृता विश्वकर्मणा विश्वते यावता आयङ्गौ कृष्णीरक्रमीतसादन्मातरं पुरः पितरं च प्रगन् स्वाहा अन्तश्चारतिरोचनास्य प्राणादापानदी व्यख्यन्महिषोदिवम् त्रिंशद्धामभिराजति वाक्पातङ्गायाधीयते प्रतिवस्तोरहत्युधीः ऋतच्चा सत्यञ्चाधीत्थान्तपसोऽध्याजायत ततो रात्र्या जायत ततः समुद्रो अरण्णवः समुद्रादृण्णवातधी संवत्सरो आजायत अहोरात्राणि वितथद्विश्वस्य विशतो वशी सूर्या चन्द्रमसौ धाता याथा पूर्वमा कल्पयत् दिवं च पृथिवीं चान्तरिक्षमथो स्वाहा सविता पश्चातात् सविता पुरस्तात् सवितोत्तरात्तात् सविता धरात्तात् सविता नः सुमतु सर्वदा आदिं सविता नो रासतां दीर्घमायुः लोकाः समस्ताः सुखिनो भवन्तु।